वेद पद्मासना या ब्रह्माच्युत शंकर देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा निःशेषजाड्यापहा। अद्य वयं चाणक्य नीति इति ग्रन्थस्य अत्र पञ्चमं श्लोकं पठिष्यामः। अतीव जिज्ञानमयः श्लोकः विद्यते। अयं दुष्टा भार्या शठं मित्रं भृत्यश्चोत्तरदायकः ससर्पे च गृहे वासो मृत्युरेव न संशयः। मृत्युरेव न संशयः। दुष्टा भार्या शठं मित्रं भृत्युश्चोत्तरदायकः ससर्पे च गृहे वासो मृत्युरेव न संशयः। पश्यन्तु, अत्र अस्मिन् श्लोके चाणक्यः राजनीतिविशारदः चाणक्यः निगदति के मृत्युतुल्याः सन्ति। मृत्युः किं करोति? मृत्युः शरीरस्यान्तं विदधाति। अतः समाजेऽपि केऽपि तादृशाः जनाः भवन्ति येषां संसर्गः मृत्युः इव भवति, मृत्युतुल्यम् एव भवति, मृत्युतुल्यः एव भवति तेषां संसर्गः। पश्यन्तु, प्रथमस्तावत् वयं तत्र पश्यामः सन्धियुक्तानि पदानि। भृत्यश्चोत्तरदायकः, भृत्यः च उत्तरदायकः इति भृत्यश्चोत्तरदायकः। भृत्यश्च भृत्यः च इत्यत्र स्तोषुनाशु इति सूत्रेण अत्र स्तुत्वसन्धि भवति। च उत्तरदायकः अत्र गुणसन्धि वर्तते। पुनश्च वासो मृत्यु अत्र हसिच इति सूत्रेण सन्धि प्रवर्तते। वासः मृत्युः इति वासो मृत्युः। मृत्युरेव मृत्युः एव इति मृत्युरेव। एवमस्ति यत्र सन्धियुक्तानि पदानि। पुनश्च पश्यामः अस्य श्लोकस्य अन्वयम्। अत्र मृत्युः एव भवति, मृत्युः एव भवति। कः मृत्युः एव भवति? तर्हि दुष्टा भार्या, पुनश्च शठं मित्रं, पुनश्च उत्तरदायकः भृत्यः, पुनः ससर्पे गृहे वासः मृत्युः एव भवति, न संशयः। तत्र अस्माभिः संशयः न विधीयते। अतः अस्य श्लोकस्य अन्वयः भविष्यति दुष्टा भार्या शठं मित्रं उत्तरदायकः भृत्यः च ससर्पे गृहे वासः च मृत्युः एव न संशयः, मृत्युः एव भवति। यदि वयं
क्रियायाः अंतर्भावं करिष्यति, अंतर्भावः यदि वयं क्रियायाः करिष्यामः तो निश्चयेनैव तस्य अर्थः इतोपि स्पष्टो भविष्यति। न संशयः, संशयः तत्र संशयः नास्ति, संशयः न अस्ति, एवमपि अस्माभिः अन्वयः विधेयः। पश्यन्तु अत्र कानि सन्ति समस्तानि पदानि। अत्र पश्यन्तु उत्तरदायकः, उत्तरं ददाति इति, उत्तरं ददाति इति उत्तरदायकः। अत्र उपसमास ससर्पे, सर्पेण सह इति ससर्पः, सर्पेण सह इति ससर्पम्। तो अत्र ससर्पे इति पदं गृहे इत्यस्य विशेषणत्वेन प्रयुक्तं विद्यते। अतः अत्र सर्पेण सह या सर्पेण सह सह यत् तत् ससर्पं, तस्मिन् ससर्पे। सर्पेण सह यत्, सर्प के साथ है जो, या सर्पः अस्ति येन सह, सर्पः अस्ति येन सह इति ससर्पम्। अतः गृह शब्दस्य विशेषणत्वेन प्रयुक्तं, गृह शब्दस्य नपुंसकलिंगे प्रयोगः भवति। अतः ससर्पे, ससर्पे इत्यस्य अर्थः यदा समासः विग्रहः करिष्यते तो सर्पेण सह यः यत्, सर्पेण सह यत् इति ससर्पं तस्मिन् ससर्पे। अत्र पश्यन्तु, आम् अत्र कानि सन्ति समस्तानि पदानि। तर्हि उत्तरदायकः ससर्पे इति पदद्वयं वर्तते अत्र समस्तपदम्। अत्र वयं पश्यामः पदानां परिचयः। दुष्ट, दुष्ट इति पदं भार्या इति पदस्य विशेषणम्। समान लिंग समान वचन समान विभक्ति दर्शनम् अत्र अस्माभिः कर्तुं शक्यते। तो दुष्टा भार्या अजन्त आकारान्त स्त्रीलिङ्ग शब्दः, क्रमावत्तस्य रूपाणि। अस्मिन् पदे प्रथमा विभक्ति एकवचनमस्ति। भार्या अजन्त आकारान्त स्त्रीलिङ्ग शब्दः, अस्मिन् पदे प्रथमा विभक्ति एकवचनं विद्यते। षठं, षठम् इति पदं मित्र इति पदस्य विशेषणम्। अतः षठम् इत्यस्य परिचयः अजन्त आकारान्त नपुंसकलिङ्ग शब्दः, फलवत् रूपाणि। अस्मिन् पदे प्रथमा विभक्ति एकवचनमस्ति। मित्रं, मित्रम् अत्र अजन्त आकारान्त नपुंसकलिङ्ग शब्दः, प्रथमा विभक्ति एकवचनं विद्यते। उत्तरदायकः, उत्तरदायकः प्रातिपदिकम् उत्तरदायक अजन्त आकारान्त पुल्लिङ्ग शब्दः। अत्र प्रथमा विभक्ति एकवचनं विद्यते। भृत्यः, अत्र प्रातिपदिकं भृत्य अजन्त आकारान्त पुल्लिङ्ग शब्दः। अत्र प्रथमा विभक्ति एकवचनमस्ति। चा इति अव्ययं, पुनश्च ससर्पे, ससर्पे इत्यस्य प्रातिपदिकं ससर्प, अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। तस्य सप्तमी विभक्तौ एकवचने भवति ससर्पे। गृहे प्रातिपदिकं गृह, अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। अस्मिन् पदे सप्तमी विभक्तिः एकवचनमस्ति। वासः, वासः अजन्त आकारान्त पुल्लिङ्ग शब्दः। अत्र प्रथमा विभक्ति एकवचनं विद्यते। मृत्युः,
अजन्त उकारान् पुल्लिंग शब्दः अस्मिन् पदे प्रथमा विभक्ति एकवचनं विद्यते। एव इति अव्ययम् भवति इति क्रियायाः अत्र अन्तर्भावः अस्माभिः करिष्यते। संशयः न अस्ति अस्ति इत्यस्य अपि पुनः अस्माभिः किं करिष्यते अन्तर्भावः करिष्यते। अतः अत्र एव न इति संशयः प्रातिपदिकं संशय अजन्त अकारान् पुल्लिंग शब्दः तस्य प्रथमा विभक्तौ एकवचने भवति संशयः। न इति अव्ययम् अस्ति क्रियायाः आनयनम् अस्माभिः विधेयम्। पश्यन्तु इदानीं अस्य श्लोकस्य का व्याख्या। दुष्टा भार्या, दुष्टा दुर्व्यवहार, कटुभाषिणी, दुष्टा दुर्व्यवहार, भार्या पत्नी, दुर्व्यवहार पत्नी, दुष्टा दुर्व्यवहार भार्या पत्नी, सटम शठम मूर्खम, मित्रम सुहृत्, उत्तरदायकः, झटिति उत्तर प्रदायकः, झटिति उत्तर दायकः, भृत्यः सेवकः, ससर्पे सर्पयुक्ति, ब्यालयुक्ति, गृहे सदने, वासः निवासः, मृत्युः एव, मृत्युः एव, अंतिमावस्था एव, संशयः भवति, मृत्युः एव भवति, संशयः संदेहः नहि तत्र अस्ति। एवम् अस्माभिः अद्य व्याख्या करिष्यते। पश्यन्तु अस्य कः आशयः। उत्तरदायकः इत्यत्र उत्तरं ददाति इति उत्तरदायकः। शीघ्र उत्तरदाता। एवम् एव अस्माभिः एतस्य व्याख्या करिष्यते। पश्यन्तु अस्य कः सरलार्थः। दुर्व्यवहार स्त्री, दुर्व्यवहार पत्नी, मूर्खम मित्रम और शीघ्रम उत्तरदाता सेवकः। यस्मिन् गृहे सर्पः अस्ति तस्मिन् गृहे निवासः। निश्चयेव मृत्युसूचकाः एते त्रयः एव मृत्युसूचकाः, मृत्युतुल्याः। तत्र संशयः न कर्तव्यः। एवम् अस्य श्लोकस्य सरलार्थः। अत्र स्पष्टतया अत्र आचार्य चाणक्यः निवेदति, लोके अस्मिन् कश्चिदपि मृत्युं नैव इच्छति। अतः मृत्यु किं भवति? शरीरस्य स्थितिः शरीरशक्ता नैव भवति। अतः यदा पर्यन्तम् अस्माभिः संसारे अस्मिन् निवासः करणीयः भवति तावत् पर्यन्तम् अस्माभिः तावान् व्यवहारः क्रियते येन अस्माकं जीवनं सुरक्षितं स्यात्। सुरक्षायाः कृते अत्र किं करणीयं? तावत् प्रथमम् एतेषां त्रयाणां त्यागः विधेयः। एवं कथ्यते।
दुष्टा भार्या, दुष्टा भार्या पश्यन्तु, या भार्या या धर्मपत्नी विकृता भवति, दुर्व्यवहारिणी भवति, दुराचारिणी भवति, तर्हि निश्चयेन सः किं करोति? निश्चयेन पत्या सह कलहं विधाय परैः सह संसर्गं विदधाति। परेण सह संसर्गं विधाय सः सामाजिकैः निन्द्यति। सामाजिकाः जनाः तादृशीं धर्मपत्नीं कुलटाम् इति वदन्ति। इयं स्त्री कुलटा अस्ति, इयं स्त्री विगताचरणवृत्ता अस्ति, एवं जनाः निगदन्ति। अतः दुष्टा भार्या, पश्यन्तु, न केवलं दुर्व्यवहारिणी, दुर्व्यवहारस्य आशयः अस्ति अत्र सा कथं वदति, यदि सा कटु वदति सर्वत्रैव, तथा परिवारे अपि किं भवति? ये जनाः भवन्ति ते अपि अप्रसन्नाः। परिवारे पत्युः मातापितरौ पुनश्च तस्य पुत्राः पुत्रीश्च भवन्ति। तो पुत्राणां पुत्रीणां च जीवने अपि तस्याः प्रभावः भवति। तेऽपि कटुभाषिणः भवन्ति, तेऽपि दुर्व्यवहारयुक्ताः भवन्ति। पुत्री अपि यथा माता तथा पुत्री इति लोके निगदितम् अस्ति। यदि माता दुर्व्यवहारा भविष्यति, निश्चयेनैव तस्याः पुत्री अपि दुर्व्यवहारा भविष्यति। इदानीं सर्वमेव परिवारः, सम्पूर्णः एव परिवारः किं भवति? कथं भूतं भविष्यति? कथं भूतः भविष्यति? अस्तव्यस्तः भविष्यति। अतः उक्तमस्ति, एका एव नारी यदि उत्तमा स्यात्, निश्चयेन परिवारः अतीव आदर्शमयः, अतीव सफलतया अग्रे सरति। यदि एका एव नारी यदि सा दुर्व्यवहारिणी, दुराचारिणी, विकृताचरिणी वर्तते, निश्चयेन सा परिवारः, सः परिवारः तथा एव भवति। अतः दुष्टेन, दुष्टया स्त्रिया सह यदि कश्चित् वसति, तस्य मृत्युः एव। यतोहि स्वार्थलाभाय, अल्पलाभाय सः पतिम् अपि नाशयितुं समर्था, नाशयितुम् अपि उद्यता भविष्यति। अतः पतिः स्वतन्त्ररूपेण तेन सह नैव वसितुं योग्यो भवितुम् अर्हति। यतोहि सः कदापि दुष्टाचरणेन नूतनां समस्याम् उपस्थापयिष्यति। अतः तेन सह तया सह वासः नैव विधेयः। यदि कश्चित् तया सह वासः करोति चेत् निश्चयेन मृत्युः एव तस्य। एवम् अत्र स्पष्टः भवति। पश्यन्तु, समाजे अपि बहवः दृष्टान्ताः भवद्भिः द्रक्ष्यन्ति। पतिः आदिवशं कार्यं करोति, प्रातः कालात् सायं पर्यन्तं। तन्मध्ये स्त्री परिवारे एव भवति। परिवारे भूत्वापि सा तत्र परैः सह या पितृभ्यां सह तत्र तस्य व्यवहारः नास्ति, तस्याः व्यवहारः सम्यक् नास्ति। सा मातापित्रोः सेवां न करोति, शुश्रूषां न करोति।
तयोः आज्ञापालनं न करोति, पुनश्च भोजनादिकं निर्माप्य ताभ्यां न ददाति, पुनः च परैः अन्यैः सह आलापं करोति, वार्तालापं करोति, पतिं नैव अभिनन्दति, अपि तु परैः सह तस्य व्यवहारः भवति, तो तादृशी दुष्टा स्त्री त्याज्या भवति, तया सह वाशः एव मृत्युः इति निगदितं का आचार्य चाणक्येन। षठं मित्रं पश्यन्तु, षठं मित्रस्य एकः अतीव सुन्दरः दृष्टान्तः अस्माभिः समाजे दृश्यते। एकः राजा और राज्ञः मित्रमासीत् एकः वानरः। एकस्मिन् समये राजा निद्रालुः आसीत्। सः शय्यायां शयनं प्रारभत। तस्य सेवकः मित्रवत्या आचरणं करोति स्म वानरः। सः तस्य सेवां कर्तुम् आरभत। अकस्मात् एका मक्षिका निद्राकाले तस्य राज्ञः मुखे अतिष्ठत्। वानरः तां मक्षिकां दृष्ट्वा स्वहस्तेन तां न्यवारयत्, परन्तु मक्षिका एकवारं तत्र उड्डीय पुनश्च इतस्ततः उड्डीय पुनश्च तस्य मुखे एव अतिष्ठत्। पुनश्च सः तां निवारयत्, परन्तु वारं वारम् एवं करणेन सः क्रुद्धः सञ्जातः। एकवारं मक्षिका राज्ञः नासिकायाम् अतिष्ठत्। क्रुद्धः वानरः अविचिन्त्येव सहसा खड्गं नीत्वा तेन खड्गेन तां मक्षिकां हन्तुम् आरभत। परन्तु मक्षिका उड्डयनं प्राप्तवती, नासिका तेन राज्ञः कर्तिता। राजा झटिति तत्र प्रबुद्धः, तस्य नासिका छिन्ना। वानरं दृष्ट्वा स अतीव क्रुद्धः सञ्जातः। अतः सः तु सेवकः मित्रवत् आचरणं तस्य, परन्तु नैव चिन्तितवान् मक्षिकायाः अपवारणं खड्गेन न भवति। मक्षिकाः अपवारणं तु सामान्येन केनचित् साधनेन भवितुं शक्नोति। एवम् अविचिन्त्येव खड्गस्य प्रयोगः तेन तिष्ठन्तीं नासिकायां तिष्ठन्तीं मक्षिकां हन्तुं सः प्रारभत। एतदर्थं नासिका छिन्ना, मक्षिका उड्डीय अन्यत्र प्राप्ता। तो एवं अस्ति षठं मित्रं। मित्रं तु प्रायः किं करोति? अस्माकं कल्याणम् इच्छति, परन्तु कल्याणम् इष्ट्वापि यदि तस्य पार्श्वे बुद्धिः नास्ति, सः विवेकी नास्ति, निश्चयेन सः अस्माकम् अपकारम् एव करिष्यति, अस्माकम् उपकारं नैव करिष्यति। अतः श्रेष्ठेन विवेकी मित्रेण सह अस्माभिः संसर्गः विधेयः, न तु षठ मित्रेण सह अस्माभिः मैत्री करणीया। यथा पश्यन्तु, अत्र मित्रैः सह कथं
यथा पश्यन्तु उक्तमस्ति एकेन कविना परोक्षे कार्ये हन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं निष्कुम्भं पयोमुखम्। यथा पश्यन्तु सठं मित्रमित्यस्य अत्र आशयः वर्तते मूर्खमित्रम्, अज्ञानिमित्रं, यस्य पार्श्वे ज्ञानं नास्ति, यस्य पार्श्वे व्यवहारः नास्ति, तादृशं मित्रम् अत्र वर्तते। अत्र दुष्टमित्रं नास्ति, मूर्खमित्रम् उक्तं विद्यते। अतः अस्माभिः एषः श्लोकः अत्र न वाच्यः। मूर्खमित्रं, सः कल्याणं तु इच्छति परन्तु बुद्धिः एव नास्ति, विवेकः नास्ति, बुद्धिः नास्ति, तर्हि सः स्वपक्षतः कल्याणं करिष्यति परन्तु तस्य कृते अकल्याणमेव भविष्यति। अतः तादृशं मित्रं नैव, तादृशेन मित्रेण सह मैत्री न कर्तव्या इति अत्र चाणक्यः स्पष्टयति। वृत्तिश्चोत्तरदायकः, तादृशः वृत्त्यः सेवकः यः वारं वारं किं करोति, भवान् किमपि कथयति सः झटिति उत्तरं ददाति। सः कथयति किमर्थम् एवं न कृतवान्, अहम् एवमर्थं न कृतवान्। स्वामी कथयति किमपि कथयति, सः झटिति एव उत्तरं ददाति, तस्य पुनश्च उत्तरं सः ददाति। तो तादृशः सेवकः वर्जितव्यः, तेन सह मैत्री न विधीया, एवम् आशयः विद्यते। तो उत्तरदायकः भृत्यः, भृत्यः कः भवति, सेवकः भवति। तो उत्तरदायकः भृत्यः, यतोहि भृत्यस्य कार्यं भवति केवलं सेवां कर्तुं। यदि सः सेवां करोति और झटिति उत्तरं ददाति, तो यत्र आवश्यकता भवति उत्तरदानस्य तदा एव भृत्येन तत्र उत्तरं दानीयम्। यत्र नास्ति आवश्यकता तत्र भृत्येन शान्तेन भाव्यम्। यदि न शान्तो भवति तत्र भृत्यः झटिति तत्र किं करोति, उत्तरं ददाति। तादृशः भृत्यः वर्जितव्यः, यतोहि स क्वचिदपि अपमानं कर्तुं शक्नोति। अतः तादृशेन भृत्येन सह अस्माकं सम्पर्कः नैव स्यात्। तादृशः भृत्यः सेवकः अस्माभिः वर्जितव्यः। पुनश्च पश्यन्तु, ससर्पे च गृहे, यस्मिन् गृहे सर्पः भवति, व्यालः भवति, सर्पः भवति, तस्मिन् गृहे अपि वासः नैव विधेयः। पश्यन्तु, एकस्मिन् गृहे यदि सर्पः अस्ति, भवान् अपि तत्र वसति, रात्रौ सर्पः आगत्य यदि दंशति चेत् तर्हि मृत्युः एव भवितुं शक्नोति। अतः तादृशे गृहे अस्माभिः वासः नैव विधेयः, यस्मिन् गृहे सर्पस्य वासः भवति, तस्मिन् गृहे वासः नैव विधेयः। यदि कश्चित् तत्र निवासं करोति, निश्चयेन तस्य मृत्युः भवति। यतोहि सर्पः इतस्ततः रात्रौ भोजनार्थम् अटति, भ्रमति, परन्तु तत्र किं भवति, यदि भवान् अग्रे तस्य पुरः भवति चेत् तर्हि सः न पश्यति यत् अयं जनः अस्य गृहस्य स्वामी वर्तते, अतः अयं जनः अस्माभिः वर्जितव्यः, एवं न चिन्तयति। सः झटिति एव दशति, दशनेन मृत्युः भवितुं शक्नोति। अतः तादृशे गृहे एव अस्माभिः वासः नैव विधेयः इत्याशयः कथयति आचार्य चाणक्यः। और यदि कश्चित्, और अत्र न संशयः इति पदस्य अत्र अर्थः वर्तते, तत्र नास्ति कश्चन अपि सन्देहः, अत्र सन्देहः न विधेयः। यदि एवं स्थितिः तत्र भवति, तत्र अस्माभिः संशयः सन्देहः न विधेयः, एवं आशयः अस्ति। तो चलिए मैं आप सभी को आज इस श्लोक का स्पष्ट
हिंदी में अर्थ बता देता हूं। आचार्य चाणक्य कहते हैं कि समाज में निवास करने के लिए और एक सुरक्षित जीवन जीने के लिए इन तीन व्यक्तियों से हमें सावधान रहना चाहिए, और ये अगर जहां हैं उनके साथ आप यदि हैं तो आपका विनाश ही होना है, इसमें संदेह की बात नहीं। पहला, दुष्ट स्त्री। ऐसी स्त्री, ऐसी पत्नी जो दुर्व्यवहार वाली है, मधुर भाषणी नहीं है, कटु बोलने वाली है और अपने परिवार की मर्यादा का ध्यान और कुल की मर्यादा का ध्यान नहीं रखने वाली है, तो ऐसी पत्नी परिवार की, कुल की विनाशिका होती है। यदि कोई व्यक्ति ऐसी दुष्ट स्त्री के साथ वास करता है, रहता है, निसंदेह वो कुल सहित स्वयं नष्ट हो जाता है। तो आचार्य चाणक्य कह रहे हैं कि दुष्ट स्त्री के साथ जो है वास करना मृत्यु के ही समान है। कैसे? तो आज आप सभी वर्तमान में इसका उदाहरण देख सकते हैं कि कोई स्त्री यदि सज्जन है, सरल है, प्रिय भाषणी है, तो परिवार में सुख, शांति, संपत्ति और समृद्धि होती है। और यदि वह विकृत आचरण वाली है तो निसंदेह है वो समस्त परिवार को दूषित कर देती है। माता पिता असंतुष्ट रहते हैं, गुरुजन असंतुष्ट रहते हैं, अतिथि असंतुष्ट रहता है और उसका प्रभाव उनके बच्चों में पड़ता है। बच्चे भी विकृत व्यवहार वाले हो जाते हैं, उनका भी आचरण ठीक नहीं रहता, क्योंकि भोजन से लेकर के अन्यत्र व्यवहार में भी व्यवहार करने वाली, व्यवहार को क्रिया में अनवर्थ करने वाली स्त्री होती है। तो उसका ये जो व्यवहार है यदि विकृत होगा तो पूरा परिवार ही विकृत हो जाता है। इस तरह, क्योंकि पुरुष अर्थार्जन में संरक्त रहता है, अर्थार्जन के लिए बहुत उद्यम करना पड़ता है, इस कारण से उसका समय बाहर ही बीतता है। परिवार की देखरेख और समस्त चीजों का ध्यान एक स्त्री ही करती है, धर्मपत्नी ही करती है। यदि उसका व्यवहार अनुपस्थित में विकृत हो जाता है तो निसंदेह परिवार विनाश की ओर चला जाता है। तो इसलिए ऐसे स्त्री को या तो त्याग दें, नहीं तो कुल सहित विनाश हो सकता है। आचार्य चाणक्य का ये निर्देश है। दूसरा उदाहरण उन्होंने दिया, शठम मित्रम, मूर्ख मित्र। मित्र का आशय ये होता है कि जो बात माने और हमारा हित चाहे, हमारे व्यसन में, कष्ट में वो हमारी सहायता करे, ऐसे व्यक्ति को हम मित्र मानते हैं। तो मित्र यदि मूर्ख है, अज्ञानी है, विवेकी नहीं है, तो वो आपका कल्याण, वो तो कल्याण चाहेगा, परंतु विवेक और बुद्धि के अभाव में वो कल्याण को अकल्याण ही कर देगा, आपका अपकार ही कर देगा। वो चाहेगा आपका कल्याण, लेकिन बुद्धि पूर्वक यदि वो कल्याण की नहीं करेगा तो आपके लिए अकल्याण, अहित ही होगा, आपकी शुभेच्छा नहीं हो सकती है। क्योंकि जिसके पास बुद्धि नहीं है, जिसके पास विवेक नहीं है, तो वो दूसरे को का कल्याण चाहता हुआ भी वो अकल्याण ही करता है, सही नहीं करता है। इसका उदाहरण एक वानर और एक राजा की कथा से हम इसको समझ सकते हैं। वहां पर एक सेवक और राजा की बात है, तो वहां पर स्वामी और सेवक की बात कही गई है। तो मूर्खता चाहे सेवक में हो चाहे मित्र में हो, वो खतरनाक होती है। मैंने अभी आप संस्कृत भाषा में आपको उसका उदाहरण बताया था। तो मित्र भी ऐसे होते हैं, और संस्कृत भाषा में उसे बताया गया है, जानीयात व्यसनी मित्रम। मित्र कौन होता है? जानीयात व्यसनी मित्रम। व्यसन माने जो है समस्या में, किसी प्रकार के संकट में जो काम आए, उसे ही हम क्या कहते हैं? मित्र कहते हैं। अंग्रेजी में भी एक बहुत सुंदर सा वाक्य आता है, ए फ्रेंड इन नीड, ए फ्रेंड इन डीड। तो जानियात व्यसनी मित्रम, ये जो है बात स्पष्ट हो जाती है। इसके बाद जो है भृत्यश्चोत्तरदायिका, ऐसा नौकर जो पल पल में स्वामी की बात का उत्तर देता है। फटाफट स्वामी कुछ कहता है
तुरंत उत्तर दे देता है। तो जो ऐसे नौकर का भी त्याग कर देना चाहिए, क्योंकि अगर सेवक और नौकर नम्र नहीं है, विनम्र नहीं है, सरल नहीं है, स्वामी की बात को ठीक से सुनता नहीं है और बिना सुने ही उत्तर दे देता है, तो ऐसा नौकर भी ऐसे नौकर के साथ भी वास करना जो है मृत्यु के समान है। ऐसे नौकर का भी त्याग कर देना चाहिए, ऐसे चाणक्य है। और एक अंतिम जो बहुत अच्छी बात कही है कि ऐसा घर जिसमें सर्प का वास हो, सर्प का निवास हो, ऐसे घर में भी वास नहीं करना चाहिए। क्यों? क्योंकि वो जो सर्प है कभी भी आपको डस सकता है, आपको हानि पहुंचा सकता है। यदि आपको ये ज्ञान है कि इस ग्रह में सर्प है, तो या तो सर्प को आप निकाल दें या फिर आप ही उसको छोड़ दें, क्योंकि उससे उसके साथ रहना वो कब आपको खतरा पहुंचा दे, आपको कष्ट दिला दे, ये पता नहीं चल सकता। अकस्मात कब आपके जीवन में कोई खतरा आ जाए। तो इसलिए आचार्य चाणक्य कहते हैं कि इन तीनों के साथ निवास करना क्या है? मृत्यु ही है। इसमें अल्प मात्र का संदेह नहीं करना चाहिए। तो आज का पाठ हम यहीं पर समाप्त करते हैं। नमस्कार।